श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 29 सर्गः। खरन्तु विरधं रामः गदापाणिम् अवस्थितं मृदुपूर्वं महातेजाः परुषं वाक्यमब्रवीत्। गजाश्वरथसंबाधे बले महति तिष्ठता कृतं सुदारुणं कर्म सर्वलोकजुगुप्सितम्। उद्वेजनीयो भूतानां नृशंसः पापकर्म कृत् त्रयाणामपि लोकानाम् ईश्वरोऽपि न तिष्ठति। कर्मलोकविरुद्धं तु कुर्वाणं क्षणदाचर तीक्ष्णं सर्वजनो हन्ति सर्पं दुष्टमिवागतम्। लोभात् पापानि कुर्वाणः कामाद्वायो न बुध्यते भ्रष्टः पश्यति तस्यान्तं ब्राह्मणीकरकादिव। वसतो दण्डकारण्ये तापसान् धर्मचारिणः किन्नु हत्वा महाभागान् फलं प्राप्स्यसि राक्षसा। न चिरं पापकर्माणः क्रूरालोकजुगुप्सिताः ऐश्वर्यं प्राप्य तिष्ठन्ति शीर्णमूला इव द्रुमाः। अवश्यं लभते जन्तुः फलं पापस्य कर्मणः घोरं पर्यागते काले द्रुमाः पुष्पमिवार्तनम्। न चिरात् प्राप्यते लोके पापानां कर्मणां फलं सविषाणामिवान्नानां भुक्तानां क्षणदाचर। पापमाचरतां घोरं लोकस्याप्रियमिच्छताम् अहमासादितो राज्ञा प्राणान् हन्तुं निशाचरः। अद्य हि त्वां मया मुक्ताः शराः काञ्चनभूषणाः विदार्य निपतिष्यन्ति वल्मीकमिव पन्नगाः। ये त्वया दण्डकारण्ये भक्षिता धर्मचारिणः तानद्य निहतः संख्ये ससैन्योऽनुगमिष्यसि। अद्य त्वां पतितं बाणैः पश्यन्तु परमर्षयः निरयस्थं विमानस्थाः ये त्वया हिंसिताः पुरा। प्रहरत्वं यथा कामं कुरु यत्नं कुलाधमा अद्य ते पातयिष्यामि शिरस्तालफलं यथा। एवमुक्तस्तु रामेण क्रुद्धः संरक्तलोचनः प्रत्युवाच खरो रामं प्रहसन् क्रोधमूर्च्छितः। प्राकृतान् राक्षसान् हत्वा युद्धे दशरथात्मजा आत्मना कथमात्मानम् अप्रशस्यं प्रशंससि। विक्रान्ता बलवन्तो वा ये भवन्ति नरर्षभाः
कथयन्ति न ते किञ्चित् तेजसा स्वेन गर्विताः प्राकृतास्त्वकृतात्मानः लोके क्षत्रियपांसनाः निरर्थकं विकथन्ते यथा रामा विकथसे कुलं व्यपदिशन् वीरः समरे कोऽभिधास्यति मृत्युकाले हि सम्प्राप्ते स्वयमप्रस्तवेस्तवम् सर्वथैव लघुत्वं ते कथनेन विदर्शितं सुवर्णप्रतिरूपेण तप्तेनेव कुशाग्निना न तु मामिह तिष्ठन्तं पश्यसि त्वं गदाधरं धराधरमिवाकम्प्यं पर्वतं धातुभिश्चितम् पर्याप्तोऽहं गदापाणिः हन्तुं प्राणान् रणे तव त्रयाणामपि लोकानां पाशहस्त इवान्तकः कामं बह्वपि वक्तव्यं त्वयि वक्ष्यामि न त्वहम् अस्तं गच्छेद्धि सविता युद्धविघ्नस्ततो भवेत् 14,000 राक्षसानां हतानि ते त्वद्विनाशात् करोम्येषः तेषामश्रुप्रमार्जनम् इत्युक्त्वा परमक्रुद्धः तां गदां परमाङ्गदः खरश्चिक्षेप रामाय प्रदीप्ताम् अशनिं यथा खरबाहुप्रमुक्ता सा प्रदीप्ता महती गदा भस्मवृक्षांश्च गुल्मांश्च कृत्वा तत्समीपतः तामापतन्तीं ज्वलितां मृत्युपाशोपमां गदाम् अन्तरिक्षगतां रामः चिच्छेद बहुधा शरैः सा विकीर्णा शरैर्भग्ना पपात धरणीतले गदा मन्त्रौषधबलैः व्याळीव विनिपातिता इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 29 सर्गः।